भास्कर अष्टकम् श्रीपद्मिनी शमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमानन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयम् आश्रयामि। सप्ताश्वम भ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिर्निर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहणादिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमुच्यतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरम् आश्रयामि। ज्योतिस्वरूपमगसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहणेन सुसेवितं च श्रीभास्करं भुवनक्षरकम् आश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरम् आश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसम्मर्गिनिगर्भं सूर्यं कृपालु मुखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकम् आश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यतश्रुतं च पठितं सततं स्मृतं च तत्र स्त्रीराणि कमलात्मकृपाविलासैः दीर्घायुर्बलति वीर्यसुधातिकानि।